श्री लक्ष्मी अष्टोत्तर शतनाम स्तोत्रम वन्दे पद्माकरां प्रसन्ना वदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदा मणिगणां नाना विरभूषणता भक्ताभिष्ट हरिहर ब्रह्मादिभि से ुक्ता सदा शक्ति सरसी जनयने सरोजहस्ते धवनरां सुखगंधम शोभे भगवती हरिवल्लभे मनोजे त्रिभुवन भूतिक मह्यम प्रकृति विकृति विद्याभूतहित प्रदान श्रद्धामि भूतिं सुरभिं नमामि परमात्मिकाम् वाचां पद्मालायां पद्मांम सुजिं स्वाहाम स्वधां सुदां धन्यां हिरणमयीं लक्ष्मीं नित्यपुष्टाम् विभावरिं आदिदिं चदिदिं दीप्तां वसुधाम वसुधारिणी नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिं मनगामरिवल्लभाम् अशोकाममृतां नीतां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम्

सृष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीति पुष्करणीं सांतां शुक्लमाद्यांबरां श्रियं भास्करीं मिल्वनिलयां वरारोहां यशस्विनीं वसुंधरां उदारांगां हरिणीं धन सिद्धिं स्त्रैण सौम्यां शुभप्रदा नृपमे स्म गदानन्दां वरलक्ष्मी वसुप्रदा शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायण समाश्रिता दिद्रध्वंसिनीं देवीं सर्वोपद्रवपरिणीं नव दुर्गां महाकाळीं ब्रह्मविष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं नासि मस्तदेववनितां लोकैकदीपाङ्कुरां का श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे भुकुन्दप्रिया मातन्नमामि कमले कमलायताक्षी श्रीविष्णुरुत्कमलवासिनी विश्वमातः क्षीरोदे कमल गौरी लक्ष्मी प्रसीद सतत नमताता